रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशनननर्तित पन्नगे अमरताडितदुन्धुभि सुन्दरं वियति गायति दैवत यौवते नमति यद्यदमुष्यशिरो शिरोहरे, परिविहाय तदुन्नतमुन्नतं परिमथन् पदपङ्करुहाचिरं व्यहरताः करतालमनोहरं त्वदवभग्नविभुग्न फणागणे गलितशोणित शोणित पार्थसि फणिपतावसीदति सन्नताः तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुत त्वदनुभाव विलीनरुदोहिताः मुनिभिरप्यनवाप्यपतैः स्तवैः नुनु श भवन्तमयन्त्रितम् फणिवधूजन भक्तिविलोकन प्रविकसत्करुणाकुल चेतसा फणिपतिर्भवताच्युत जीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकं व्रजवारिधि मध्यगम् ಫಣಿರಿಪೂರ್ಣ ಕೋತಿ ವಿರೋಧಿ ತವದ್ವಚನಾ ಫಣಿಪತಿರ್ನಿಗಾದುರಗೈ ಸಮಂ. फणिवधूजन दत्तमणिव्रज ज्वलितहारदुकूल विभूषितः तटगतैः प्रमदाशुविमिश्रितैः समगताः स्वजनैर्दिवसावधौ निशि पुनस्तमसा प्रजमन्दिरम् प्रजितुमक्षमयेव जनोत्करे स्वपिति तत्र भवच्चरणाश्रये दव समन्ततः प्रबुदितानथ पालय पालय इत्युदयदार्तरवान् पशुपालकान् अवितुमाशुपपाथ महानलं किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णतये वै पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैः मुदितैर्विभो हर हरे दुरितैः सह मे गदान् नारायण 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 நாராயண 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 ஸ்ரீ கிருஷ்ணாப்பணம்